सङ्कटनाशनगणेशस्तोत्रं नारद उवाचा प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुक्कामार्तसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं चाषष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं नवमम्बालचन्द्रञ्च दशमन्तु विनायकम् एकादशं गणपतिं तु गजाननं द्वादशैतानि नामानि त्रिसन्धं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थे लभते विद्यां धनार्ते लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिम् जपेत् गणपतिस्तोत्रं षट् विश्माशैः फलं लभेत् संवस्तरेण सिद्धिं च लभते नात्र सञ्चयः ब्राह्मणेभ्य चालिखित्वा यः समर्पयेत् तस्य विद्या भवे सर्वा गणेशस्य प्रसादतः